कर्मणा मनसा वाचा सर्वदा आराधयेत् गुरुं दीर्घदण्डं नमस्कृत्य निर्लज्जो गुरुसन्निधौ शरीरम् इन्द्रियं प्राणम् अर्थ स्वजनबान्धवान् आत्मदारादिकं सर्वं सद्गुरुभ्यो निवेदयेत्। गुरुः एको जगत्सर्वं ब्रह्मविष्णुशिवात्मिकं गुरोः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुम्। सर्वश्रुतिशिरोरत्नविराजितपदाम्बुजं वेदान्तार्थप्रवक्तारं तस्मात् सम्पूजयेत् गुरुम्। यस्य स्मरणमात्रेण ज्ञानम् उत्पद्यते स्वयं स एव सर्वसम्पत्तिः तस्मात् सम्पूजयेत् गुरुम्। कृमिकोटिभिः आविष्टं दुर्गन्धमलमूत्रकं श्लेष्मरक्तत्वचा मांसैः नद्धं च एतत् वरानने। संसारवृक्षम् आरूढाः पतन्ति नरकार्णवे यः तान् उद्धरते सर्वान् तस्मै श्रीगुरवे नमः। गुरुः ब्रह्मा गुरुः विष्णुः गुरुः देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुः उन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः।